येन मन्त्रप्रभावेण चण्डीजाप शुभो भवेत्। न कवचं न अर्गलास्तोत्रं कीलकं न रहस्यकम्। न सूक्तं नापि ध्यानं च न न्यासं न च अर्चनम्। कुञ्जिका पाठमात्रेण दुर्गा पाठफलं लभेत्। अति गुह्यतरं देवी देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन स्वयोनीव पार्वती। मारणं मोहनं वश्यं स्तम्भन उच्चाटन आदिकं पाठमात्रेण संसिध्येत्।